ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 57 पाठः गतपाठः प्रवृत्तः। अस्मिन् 57 पाठे तत्र सर्वादौ अस्माभिः तावत् सूत्रं तत्र पठितम्। आमन्त्रितं पूर्वमविद्यमानवत् नाम इत्यस्मिन् सूत्रे यः विचारः तत्र इमं मे गंगे यमुने सरस्वती इत्यादि मंत्रे अवशिष्टः आसीत् विगते पाठे सः विचारः पूर्णतान्नीतः। तत्र च मूलतः नाम ग्रन्थे किमुक्तं व्याख्यात्रा च कथं तस्य प्रतिपादनं कृतं तत्र कश्चन पाठभेदः अस्ति इति तत्पाठभेदानुसारमपि अत्र सिद्धान्तसङ्गतिः भवत्येव इत्येते विषयाः पठिताः। तत्र इमं मे गंगे च यमुने इति मन्त्रे यमुन इत्यादिभ्यः प्राचीनानाम् आमन्त्रितानाम् अविद्यमानवद्भावे अपि मे शब्दमेव आश्रित्य सर्वेषां निघातः नाम सर्वेषाम् अनुदात्तत्वं भवति इति अयं विषयः तत्र दृष्टः। विशेषस्तु नाम तदेव मे इति यः एकः तत्र शब्दः अथवा मे इति यत् पदं वर्तते तदादाय एव तत्र सर्वेषाम् अनुदात्तत्वं भवति इति पठितं। तदनन्तरं तत्र अविद्यमानवद्भावस्य निषेधविधायकं सूत्रम् अग्रिमम् अस्माभिः पठितं। तत्र नामन्त्रिते समानाधिकरणे सामान्यवचनम् इति तत्र उक्तं यत् विशेष्यं समानाधिकरणे विशेषणे आमन्त्रिते परे न अविद्यमानवत् स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। सामान्यवचनम् इति पदद्वारा एव विशेष्य विशेषणयोः उभयोः अपि अर्थः अत्र लब्धः। तत्सर्वम् अस्माभिः विस्तरेण व्याख्यायां पठितम्। तदनन्तरं तत्र हरे दयालो नः पाहि इति उदाहरणं दृष्टम्। अत्र नः इति तत्र अस्मान् इत्यस्य स्थाने नस् इति आदेशः भवत्येव इति तत्र दृष्टम्। यतोहि अविद्यमानवद्भावस्य अभावः अत्र अस्ति इति कारणात् पदात् परत्वम् अस्मान् इत्यस्य लभ्यते। अतः तस्य नः इति आदेशः नस् इति आदेशः भवत्येव। अग्ने तेजस्विन् अत्र तदेव निघातत्वं भवति। ततश्च तत्र मूले उक्तं यत् विभाषितं विशेषवचने अत्र भाष्यं बहुवचनम् इति वक्ष्यामि इति। ततः बहुवचनं विशेष्यं समानाधिकरणे आमन्त्रिते विशेषणे परे अविद्यमानवद्वा इति विभाषितं विशेषवचने इति प्रसङ्गानुरोधेन एतत् सूत्रविषये अपि उक्तम्। अतः बहुवचनान्ततया अस्य सूत्रस्य उदाहरणानि भवन्ति। नाम विभाषितं विशेषवचने इत्यस्य यूयं प्रभवः देवाः शरण्याः युष्मान् भजे वो भजे इति वा। अपि च अत्र अन्वादेशे अपि वैकल्पिकाः एते आदेशाः भवन्ति इति तत्र अस्माभिः पठितम्। ततः दकारान्तेषु अन्तिमः शब्दः सुपाद् शोभनोपादौ यस्य सः सुपाद् अथवा सुपात् इति भवति इति अस्माभिः तत्र पठितम्। तत्र
विभाषा सुपूर्वस्य इत्यनेन अकारस्य लोपः भवति। किञ्च ततः परं तस्य नाम लुप्तस्य पाद इत्यस्य, यद्यपि पाद इत्यस्य लोपः न भवति, परन्तु तस्य अन्त्यस्य एव तत्र लोपः भवति। अतः तत्र अस्माभिः पादः पत् इति सूत्रम् अत्र विशेषतया पठितम्। तत्र तस्य अर्थः दृष्टः। पाच्छब्दान्तं यदङ्गं तद् अङ्गमपि किं नाम भम् इति तत्र पठितम्। पादशब्दान्तं यदङ्गं भम्, तदवयवस्य पाच्छब्दस्य पदादेशः स्यात्। नाम तत्रापि पाच्छब्दस्य इति कथनस्य प्रयोजनं सूत्रार्थकरणवेलायां निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषां प्रति इङ्गितं कृतं वर्तते ग्रन्थकारेण। तत्सर्वम् अस्माभिः गते पाठे पठितम्। समीचीनम्। अतः तदेव नाम तत्र सुपात् सुपाद्, सुपादौ सुपादः, सुपादं सुपादौ, आन्तं तत्र सुपदे सुपदः, सुपदः सुपदोः, सुपदि सुपत्सु इत्यादीनि सर्वाणि अपि उदाहरणानि सुपादशब्दस्य अस्माभिः दृष्टानि। एवञ्च दकारान्ताः शब्दाः पादः पत् इति सूत्रपठनेन उपसंहृतिं नीताः। ततः थकारान्तेषु वयं प्रविष्टाः। तत्र थकारान्तेषु अग्निमथ् इति शब्दः दृष्टः, दृश्यमानः च वर्तते, नाम पठ्यमानः च सः शब्दः तत्र वर्तते। तत्र मन्थविलोडने इति धातु एकः धातुः गणद्वये दृश्यते, भ्वादौ अपि क्रियादौ अपि। अतः उभाभ्यामपि तत्र क्विप् भवति। क्विपि सति अनिदितां हलबुधाय लोपः इति पठिष्यमाणेन सूत्रेण नकारस्य लोपः भवति यदि सः धातुः अनिदित् वर्तते तर्हि। अतः तत्र तन्नाम मथ, नाम अत्र अग्नि उपपदं स्वीक्रियते। अग्निं मन्थति अथवा अग्निं मथ्नाति इत्येतस्मिन् विषये अग्निमथ इति स्थितिः स्वीकृता। ततः सौपरतः, नाम अग्निमथ इति थकारान्तशब्दः सौपरतः जष्ट्वे चर्त्वे च तत्रापि विकल्पेन चर्त्वे रूपद्वयम् अग्निमद् अग्निमथौ इति रूपद्वयम् अत्र भवति इति गते पाठे अस्माभिः पठितम्। इति एतावान् विचारः तत्र गते पाठे अस्माभिः श्रुतः। अयञ्च अस्माकं क्रमे तत्र हलन्तपुल्लिङ्गप्रकरणस्य 57 पाठः प्रवृत्तः। तत्रापि गतपाठस्य अन्ते पङ्क्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अथ थकारान्ता निरूप्यन्ते अग्निमदिति मन्थविलोडने इति भ्वादौ, मन्थविलोडने इति क्रियादौ, उभाभ्याम् अपि क्विपि अनिदिताम् इति न लोपे अग्निमथ इति रूपं। ततः सुपदुपत्तिः सौजस्त्वचर्त्वे इति भावः। एवम् एतावान् व्याख्यायाः च भागः अस्माभिः स्पृष्टः। अधुना अस्माकं क्रमे तत्र हलन्तपुल्लिङ्गप्रकरणस्यास्य 58तमः पाठः अथवा 58 पाठः अग्रे आरब्धो भवति। तत्र कथयति व्याख्याता कथयति भ्यामादौ इति। भ्यामादौ अपि अग्निमथ इत्यस्य रूपाणि वयं पश्यामः, परन्तु ततः पूर्वं
प्रथमा विभक्तेः द्विवचने किं रूपं कथं च स्यात् रूपं तदपि द्रष्टव्यं। द्विवचने इति चेत् अग्निमथौ इति रूपं भवति, पदान्तकार्याणि न भवन्ति, अर्थात् थकारस्य तत्र जस्त्वं वा अथवा तत्र चर्त्वं वा इत्यादिकं न भवति। अतः अग्निमथौ इति तत्र रूपं भवति। बहुवचने अग्निमथः नाम निमित्ताभावान् न भवति इति, किं जष्ट्वादिकं यथा प्रथमाविभक्तेः एकवचने विहितं तथा न भवति इति। बहुवचने अग्निमथः इति रूपं। ततः द्वितीयाविभक्तेः एकवचने अग्निमथम् अं प्रत्ययः भवति, औ प्रत्यये परतः अग्निमथौ। ततश्च शसः परतः भवति, अतः तत्र अग्निमथः इति च रूपं भवति। तदनन्तरं तत्र नाम अत्र भवद्भिः अवधानं कृतं स्यादेव, यतोहि स्वादिषु असर्वनामस्थाने इत्युच्यते। असर्वनामस्थाने स्वादौ परतः एव पदसंज्ञा भवति, नान्यथा। एवं खलु तत्रापि अजादिः यजादिः यदि भवति तर्हि तदपि न भवति, तदा भसंज्ञा भवति इति वयं जानीमः। अतः तत्र नाम अग्निमथौ अग्निमथः इत्यादिषु तत्र अन्ते पदकार्यं न दृश्यते। प्रथमाविभक्तेः एकवचने तु सुलुप्यते, तत्तु अन्ते एव अस्ति इति कृत्वा तत्र पदान्तकार्याणि सम्भवन्ति इति भावः। तृतीयाविभक्तेः एकवचने अग्निमथा, अग्निमथ इति भवति, टा प्रत्ययः तस्य आ इति अवशिष्यते, अग्निमथा इति रूपं भवति। द्विवचने नाम भ्यां प्रत्ययः भवति द्वितीयायां, तत्र कथयति व्याख्याता भ्यामादौ जष्ट्वेन थस्य दः इति। एवं खलु स्वादिषु सर्वनामस्थाने इत्यनेन तत्र पदत्वं भवत्येव, अतः झलाञ्जषोन्ते इत्यनेन थस्य दः नाम जष्ट्वं भवति, अतः अग्निमद् भ्याम् इति मेलनेन अग्निमद्भ्याम् इति रूपं तत्र सिद्धं भवति। तदेव कथयनस्ति अग्निमद्भ्याम् इति। तर्हि बहुवचने अग्निमद्भिः, चतुर्थी अग्निमथे अग्निमद्भ्याम् अग्निमद्भ्यः, पंचमी अग्निमथः अग्निमद्भ्याम् अग्निमद्भ्यः, षष्ठी अग्निमथः अग्निमथोः अग्निमथां, सप्तमी अग्निमथि अग्निमथोः। सप्तमी विषये कथयति सुपि खरि च इति चर्त्वम् अग्निमत्सु, अग्निमत्सु चर्त्वं भवति, थकारस्य स्थाने तकारः आगच्छति, अग्निमत्सु अग्निमत्सु इति रूपं बहुवचने भवति। तत्र सम्बोधनमपि वक्तव्यं खलु, हे अग्निमत् हे अग्निमद्, हे अग्निमथौ हे अग्निमथः इत्येवं रीत्या सम्बोधने अपि अत्र रूपाणि भवन्ति इति मूले कृतः विचारः सम्पन्नः। व्याख्याता तत्र कञ्चन विशेषं कथयन्नस्ति। कथयति मथे विलोडने, एदित् धातुः अपि कश्चन दृश्यते, मथे विलोडने, तस्य मथ इति अवशिष्यते, अनुनासिकः नास्ति तस्मिन्, मूलतः एव अनुनासिकः नास्ति। कथयति इत्यस्य अपि एतदेव रूपं, मथे विलोडने इत्येतस्यापि एतदेव रूपम्, एतद् नाम अग्निमत्सु इति किल। सर्वाणि रूपाणि तु सत्यं सत्यम् एवमेव सत्यं, यतोहि यः तत्र नोपधः युक्तः प्रयोगः दृष्टः,
नाम अनुनासिकयुक्तः शब्दः अथवा अनुनासिकयुक्तः धातुः यः स्वीकृतः तत्र तु अनुनासिकस्य लोपः एव अस्माभिः दृष्टः खलु। एवं किल। अतः तत्र तु न एषा व्यवस्था, नाम तत्र एवमेव रूपाणि भवन्ति। नाम मथ इति धातुं यदि स्वीकुर्मः तत्रापि यथा रूपाणि अधुना उक्तानि तद्वदेव रूपाणि सन्ति, परिवर्तनं नास्ति। कथयति मथिहिंसा क्लेशनयोः इति कश्चन धातुः, सः इदित् धातुः। कथयति इदितस्तु न लोपाभावात् अग्निमन् अग्निमन्थौ इत्यादि। तत्र तु नकारस्य लोपः न भवति। केन? अनिदितां हलोपधायाः ङिति। अनिदितां हलोपधायाः ङिति कुतः न भवति? यतोहि अनिदितः सन्ति ये धातवः तेषामेव सः लोपः उच्यते, न तु अन्येषां। प्रकृते अयं मथिहिंसाक्लेशनयोः इति धातुः अनिदित् नास्ति, अयं धातुः इदित् अस्ति। अतः अनिदिताम् इत्यादिना सूत्रेण प्रकृते अस्य नुमः लोपः भवितुं नार्हति। नुं च अत्र कुतः लभ्यते इति चेत् इदितो नुं धातोः इति सूत्रात् अत्र नुं लभ्यते। एवं खलु। अतः प्रकृते तत्र तन्नाम अत्र अग्निमन् अग्निमन्थौ इत्यादीनि रूपाणि भविष्यन्ति। तर्हि कथम्? अग्निमन् अग्निमन्थौ अग्निमन्थः, हे अग्निमन् हे अग्निमन्थो, हे अग्निमन्थौ हे अग्निमन्थः, अग्निमन्थम् अग्निमन्थौ अग्निमन्थः, अग्निमन्था अग्निमन्थ अग्निमन् अग्निमन् अग्निमन्था अग्निमन्भ्याम्। एवं किल। अग्निमन्भिः, यतोहि नुं स्थास्यति तथैव। अग्निमन्थे अग्निमन्भ्याम् अग्निमन्भ्यः अग्निमन्थः अग्निमन्भ्याम् अग्निमन्भ्यः अग्निमन्थः अग्निमन्थोः अग्निमन्थाम् अग्निमन्थे अग्निमन्थोः अग्निमन्त्सु। एवम् अत्र रूपाणि अवगन्तव्यानि इति मूले अनुक्तोऽपि विचारः कश्चन व्याख्यात्रा स्पष्टतायै उक्तः इति। नाम अन्यान् धातून् यदा भवन्तः अत्र अग्नि इति उपपदे स्वीकुर्वन्तः सन्ति तर्हि तत्र किञ्चित् एतं विवेकं कुर्वन्तु। तत्र नुम् अस्ति वा न वा, अस्ति चेत् तस्य लोपः नाम अनिदिताम् इति सूत्रद्वारा लोपस्य अर्हता अस्ति वा न वा इत्यादिकम्। अतः क्वचित् रूपभेदः भवितुम् अर्हत्यपि, क्वचित् नास्त्यपि। कथयति इतिथान्ताः, मूलेऽपि दृश्यते इतिथान्ताः। समीचीनं। नाम थकारान्ताः शब्दाः सम्पन्नाः। तर्हि अत्र नूत्नं सूत्रविशेषं वयं न पठितवन्तः। नाम एतावता पठितैः सूत्रैः एव थकारान्तानाम् एतेषां सिद्धिः तत्र सम्पन्ना। अग्रे कथयति अथ चकारान्ता निरूप्यन्ते इति। चकारान्तः शब्दः तत्र खपच्छाठ चटतव तत्र वर्णक्रमे अग्रिमः क्रमः वर्तते चकारस्य। अत्र केचन विशिष्टाः विचाराः अस्माभिः वर्तन्ते, श्रोतव्याः, ज्ञेयाश्च। अतः तत्र आरम्भं करोति। अथ चकारान्ता निरूप्यन्ते। व्याख्याता कथयति ऋत्विगित्यादिसूत्रेण इति नाम मूले द्रष्टव्यं। किमुक्तं? ऋत्विगित्यादिसूत्रेण अञ्चेः सुप्युपपदे क्विन्। तत्र ते नाम ऋत्विगादयः क्विन्नन्ताः निपात्यन्ते इति पठितं खलु पूर्वं। कस्मिन् कस्मिन् धातौ किं किं निपातितं वर्तते इति ऋत्विगदृगसर्गदिगृह्णिगञ्चुजुगुञ्चाञ्च इति सूत्रपठनवेलायां तत्र युङ् इति प्रयोगसाधनवेलायाम् अस्माभिः विस्तरेण पठितं किल। अतः तत्र
चकारान्तानां क्रमः अधुना उपस्थितः इति कृत्वा इदानीं तत्र उपस्थापनं कुर्वन्नस्ति, अथवा चकारान्तः शब्दः तत्र यः सम्भवति तद्विषये अत्र इदानीं कथयन्नस्ति ग्रन्थकारः। कथयति प्रअञ्चति इत्यर्थे अञ्चुगतिपूजनयोः इति गत्यर्थकात् धातोः नोपधात् क्विन् इत्यर्थः। एवं खलु। तत्र प्र इति उपसर्गोऽपि स्वीकर्तव्यः। एवं खलु। प्र अञ्चति, प्रकृष्टतया अञ्चति, प्र उपसर्गस्य अर्थः अथवा प्र उपसर्गयोजनबलात् धातोः अर्थान्तरम् अथवा विशेषार्थग्रहणत्वं स्वाभाविकतया भवितुमर्हत्येव। अस्तु, अग्रे कथयति। तर्हि किं जातं? प्रअञ्चति इत्यर्थे अञ्चुगतिपूजनयोः उदित्सः धातुः खलु, अञ्च इति तत्र स्वीकरिष्यते। कथयति इति गत्यर्थकात् धातोः नोपधात् क्विन् इति नाम सूत्रेण निपात्यते खलु। कदा? सुपि उपपदे, नाम सुप् तत्र उपपदत्वेन यदा स्वीक्रियते। प्रकृते प्र इति सुप् उपपदत्वेन अस्माभिः स्वीक्रियमाणः वर्तते। नाम उपपदसमासस्य अयं विषयः भवति। उपपदसमासप्रपञ्चनं तु तत्र समासेषु उपपदमतिङ् इति सूत्रं पुरस्कृत्य करिष्यते। सम्यक्। कथयति पूजार्थस्य त्वग्रे वक्ष्यते। नाम प्रकृते गतिपूजनयोः इति द्वयोः अर्थयोः अञ्चधातुः अथवा अञ्चुधातुः अस्ति खलु। तत्र प्रकृते सद्यः गत्यर्थकात् धातोः नोपधात् क्विन् इति उच्यमानं वर्तते। पूजार्थत्वम् अस्य यद् भवति तत्र कश्चन विशेषः अस्ति वा, तद् वयम् अग्रे कथयिष्यामः इति कथयन्नस्ति व्याख्याता। अस्तु, कथयति क्विनि हलन्त्यमिति नकारः इत्। एवं किल। किमवशिष्टं? क्वि। इकारः उच्चारणार्थः। किमवशिष्टं? क्व। लशक्वदद्धिते इति ककारः इत्। किमवशिष्टं? व। वेरपृक्तस्य इति वकारलोपः। किमवशिष्टं? किमपि नावशिष्टं। कथयति प्र अनच् इति स्थिते, यतोहि अञ्च इत्यत्र मध्ये यः चवर्गपञ्चमः श्रूयते ञकारः, सः तु अनुस्वारपरसवर्णाभ्यां लब्धो वर्तते। वस्तुतः मूलतः तत्र नकारः एव वर्तते। सम्यक्। लक्ष्यं किम् अस्ति? नाम किमर्थम् अयं विचारः आरब्धः इति चेत् प्राङ्प्राञ्चौ प्राञ्चः इत्यादीनि उदाहरणानि साधनीयानि वर्तन्ते। अतः नाम तदेव प्राङ् अर्थात् प्राचीनः इति। नाम तत्र प्रकृते प्रअनच इति स्थितिः लब्धा वर्तते। प्रअञ्च इति स्थिते अत्र प्राञ्च इत्यत्र यः अनुनासिकः वर्तते नकारः, तस्य लोपः कर्तव्यः वर्तते। तस्य लोपार्थम् अग्रे सूत्रम् इदानीम् आरभ्यमाणम् अत्र वर्तते। तच्च सूत्रं वर्तते एवं। कथम्? अनिदितां हल उपधायाः इति। सम्यक्। इदं सूत्रम् अधुना पठनीयं वर्तते। अपि च शास्त्रे असकृत् अस्य सूत्रस्य आवश्यकता अग्रिमेषु प्रकरणेषु भविष्यति। अतः जागरूकतया सूत्रमिदम् अस्माभिः अवधारणीयं बुद्धौ। अस्तु, पदच्छेदमादौ पश्यामः। अनिदितां षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः बहुवचनान्तं भवति। ततः
हलः इति द्वितीयं पदं सूत्रे भवति। एवं खलु। इदं षष्ठ्यन्तं भवति, एकवचनान्तं भवति। उपधायाः इत्यपि षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। अवयवषष्ठी अत्र भवति। उपधायाः ततः लोपः इति अग्रिमं पदं भवति। नैव लोपः इति तु नास्ति, क्षन्तव्यः। ङिति ङिति इति सप्तम्यन्तं पदं भवति। सप्तमे विभक्तेः एकवचनान्तं भवति। एवं खलु। तत्र कच ङच ङौ ङौ इतौ यस्य तत् ङित् तस्मिन् ङिति। एवं रीत्या विग्रहः व्याख्यात्र मूले एव अग्रे वक्ष्यते। अनिदिताम् इत्यस्यापि विग्रहः व्याख्यात्र मूले न क्षन्तव्यः, नाम व्याख्यायाः मूले वक्ष्यते इति मम विवक्षितमासीत्। किञ्च अनिदिताम् इत्यस्यापि विग्रहः वक्ष्यते। आदौ किं कथयन्नस्ति व्याख्याता इति पश्यामः। कथयति अङ्गस्य इति अधिकृतं बहुवचनेन विपरिणम्यते इति। एवं किल। नाम अङ्गाधिकारे इदं सूत्रं भवति। षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रमेव अङ्गस्य इति भवति। सप्तमाध्यायान्तं प्रवर्तते। अतः अङ्गाधिकारे इदं भवति, अङ्गस्य इति लभ्यते। तदेव नाम तस्य अधिकारः अत्र वर्तते इति कथयति। इत्यधिकृतं बहुवचनेन विपरिणम्यते। सम्यक्। तत्र अग्रे उक्तं हल इति तद्विशेषणं। सूत्रे उक्तं हलः इति पदं तस्य विशेषणं भवति। अतः तदन्तविधिः लभ्यते। नाम तदन्तविधिना हलन्तात्, हलन्तानां, हलन्तस्य, हलन्तानां वा इति अर्थः तत्र लभ्यते। सम्यक्। अग्रे कथयति अनिदिताम् इत्यपि तद्विशेषणम्। एवं खलु। कथयति इत् ह्रस्वः इकारः। नाम इदम् अनिदिताम् इत्यस्य विग्रहं कथयन्नस्ति। अनिदिताम् इत्यत्र मूलशब्दः कः? अनिदित्, तेषाम् अनिदिताम् इति। परन्तु अनिदित् इति शब्दः यः, तस्य विग्रहः खलु कर्तव्यः। अथवा अनिदिताम् इत्यस्य विग्रहः उच्यमानः वर्तते। कथयति इत् ह्रस्वः इकारः। इत् इति संज्ञकः येषां, तानि, इदिन्ति। इत् येषाम्। एवं खलु। इत् येषां नाम धातुरूपाणाम् अथवा धातुरूपस्य धातुरूपाणि धातुरूपाणि अथवा धातुः इत्याख्यानि शब्दस्वरूपाणि यानि वर्तन्ते तेषां, नैव धातुरूपाणि धातुः इत्याख्यानि शब्दरूपाणि यानि सन्ति तानि इदन्ति। पुंलिङ्गतयापि विग्रहः भवितुमर्हति। कथं पश्यन्तु। इत् येषां ते इदितः। इदितौ इदितः नाम धातवः। धातुः इति तत्र अन्यपदार्थः यदि पुल्लिङ्गतया स्वीक्रियते तर्हि इत् येषां ते इदितः। इत् येषां केषां धातुरूपाणां भू एध इत्येतेषु एव केचन ये इदितः वर्तन्ते, नाम इकारः येषाम् इत् वर्तन्ते तर्हि ते इदितः वर्तन्ते। एवं पुल्लिङ्गतयापि विग्रहः कर्तुं शक्यते। व्याख्यात्र नपुंसकलिङ्गतया विग्रहः कृतः वर्तते। विषयस्तु समानः एव। अस्तु। कथयति न इदिन्ति, अनिदिन्ति।
नाम इदिन्ति इति नपुंसकलिङ्गे बहुवचने भवति। इदित् इदिति इदन् इदित् इदिति इदिन्ति जगत् जगति जगन्ति। इदमेव यदि नाम अन्यपदार्थस्य पुल्लिङ्ग पुल्लिङ्गत्वविशेषानुरोधेन नाम पुल्लिङ्गत्वानुरोधेन पुल्लिङ्गे यदि वक्तव्यः तर्हि इदित् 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 इदितो इदितः एवं रीत्या रूपाणि भवन्ति। सम्यक्। ततः न कथयति न इदिन्ति अनिदिन्ति तेषाम् अनिदिताम् अथवा न इदितः अनिदितः तेषाम् अनिदिताम् इत्येवं रीत्या अपि पुंसि अपि विग्रहः अत्र प्रदर्शयितुं शक्यते। उक्तमेव यत् अवयवषष्ठी भवति उपधायाः इत्यत्र तत् कथयति। अवयवषष्ठ्यन्तम् एतत् उपधायाः इत्यत्र अन्वेति। ओ अवयवषष्ठ्यन्तम् इदम् अस्ति किम् अनिदिताम्। सम्यक् सम्यक्। यतोहि अनिदिताम् उपधायाः इत्यत्रापि तदेव आगतम् अग्रिममेव वाक्यम् अस्ति पश्यन्तु। उपधायाः इत्यपि अवयवषष्ठ्यन्तं नाम अनिदितः अथवा अनिदिन्ति यानि वर्तन्ते अथवा अनिदितः ये धातवः वर्तन्ते तेषां या उपधा वर्तते तस्याः उपधायाः तत्र यः कश्चन वर्तते तस्य लोपः भवति। सः कः तत्तु वक्ष्यते। कथयति तच्च नाम उपधायाः इति अवयवषष्ठ्यन्तं तच्च श्नान्नलोपः इत्यतः न इति अनुवृत्ते लुप्तषष्ठीके अन्वेति। सूत्रमेकं वर्तते श्नान्नलोपः श्नात् न लोपः श्नात् नस्य लोपः श्नात् नकारस्य लोपः इति तत्र विवक्षितं भवति। नाम तत्र लुप्तषष्ठ्यन्तं पदं भवति न इति अर्थात् नकारस्य अथवा नस्य इति तत्र अर्थः विवक्षितः भवति। कथयति इत्यतः न इत्यनुवृत्ते लुप्तषष्ठीके अन्वेति किम् उपधायाः इति नाम उपधायाः यः नकारः अथवा उपधः भूतः यः नकारः एतावत् अस्यापि सम्बन्धः नाम उपधायाः इत्यस्य अपि सम्बन्धं तत्र अनुवृत्तेन पदेन सह सम्बन्धं सर्वम् उक्त्वा इदानीं ङिति इत्यस्य विग्रहं कथयति कच ङच ङौ इतौ यस्य अर्थात् ङौ इतौ यस्य इति विग्रहः। ङौ इतौ यस्य सः ङित् तस्मिन् ङिति एवं खलु। सप्तमी विभक्तिः अस्ति अतः अत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते। सम्यक्। कथयति तदाह हलन्तानाम् इत्यादिना नाम सूत्रार्थं कथयति। हलन्तानाम् अनिदिताम् अङ्गानाम् अङ्गं किं भवति वयं जानीमः। उपधायाः नस्य लोपः स्यात् किति ङिति च एवं खलु। अङ्गानि अपेक्षितानि कीदृशानि अपेक्षितानि अनिदितानि अपेक्षितानि कीदृशानि पुनः च अपेक्षितानि हलन्तानि अपेक्षितानि हल् तेषाम् अन्ते भवेत्। तेषां यः नकारः उपधः भूतः अथवा उपधायाः यः नकारः तस्य लोपः भवति परन्तु परतः कश्चन कित् अपेक्षितः अथवा कश्चन ङित् वा भवतु इति सूत्रस्य अर्थो भवति।
कथयति इति चकारात् पूर्वस्य नकारस्य लोपः। क्व पठितः? प्र अनज् इत्यत्र विषये इदमुच्यमानं वर्तते। प्र अनज् नाम तत्र अञ्चु धातुः अस्ति, सः अनिदित् अस्ति, हलन्तः वर्तते, यतोहि उकारः तु तत्र अनुबन्धभूतः वर्तते, अनुबन्धानां तु ग्रहणं न कुर्मः। एवं खलु। ततः तत्र नाम नकारः यः वर्तते तस्य नकारस्य लोपः अत्र भवति। प्र अच् नाम सर्वाणि निमित्तानि अत्र सन्ति एव। अतः विद्यमानः यः नकारः वर्तते उपधाभूतः अनज् अथवा उपधायाः यः नकारः वर्तते अलहन्त्यात् अलोन्त्यात् पूर्वोपधा इति शास्त्रानुसारं तस्य लोपः भवति। प्र अच् प्राच् इति स्थितं, नाम प्र अच् इत्यवस्थायां सवर्णदीर्घः भवति, अकसवर्णे दीर्घः इत्यनेन प्राच् इति लभ्यते। लक्ष्यं तु किम् अस्ति? प्राङ्। कथयति तस्मात् सुबुत्पत्तिः प्राच् सु इति आयातम्। सम्यक्। तर्हि प्रकृते मूले यदि पश्यामः, सुटि विशेषणाः नाम सुट् सुवौजसम् औट् इति सुटि परतः तत्र विशेषः उच्यते। यद्यपि सः विशेषः पठितपूर्व एव, तथापि अत्र स्मार्यते। कथयति उगितजाम् इति नुम् इति। एवं खलु। तत्र एतेन तत्र नुम् इति आगमः भवति। सूत्रमिदम् उगितजां सर्वनामस्थाने धातोः इति सूत्रं पूर्वं पठितमेव वर्तते। नैव उगितजां सर्वनामस्थाने धातोः विषयः तत्र चर्चितो वा? सत्यं अधातोः इत्युक्तं खलु। उगितजां सर्वनामस्थाने धातोः, इदानीम् अयं धातुः नास्ति खलु, प्राच् इति। अधुना नास्ति, पूर्वं तत्र आसीत्, तस्य एकः देशः अञ्च् इति धातुत्वेन स्वीकृतः। अधुना तु क्विन्नन्ततया प्रातिपदिकत्वम् अस्य वर्तते। सम्यक्। कथयति तर्हि नुम् जातः, स च मिदजोन्त्यात् परः इति परिभाषाबलात् क्व आगत्य स्थास्यति इति वयं जानीमः। सम्यक्। कथयति अग्रे सौविशेषणाः नाम प्रान् च सु इति खलु स्थितिः लब्धा वर्तते। प्रान् च सु। अपि च अत्र इदं न शङ्कनीयं, पूर्वमेव नुम् आसीत्, लोपं कृत्वा पुनः तस्य विधानं कुतः इति चेत्, पूर्वमेव यः नकारः अस्ति, पूर्वं नुम् नासीत्, नकारः यः अस्ति, सः नकारः सर्वत्र नापेक्षितः, अतः तस्य लोपः कर्तव्यः। एवं खलु। प्रकारान्तरेण अत्र नकारः अपेक्षितः, तदर्थं नुम् अस्ति। तच्च नाम अञ्च इत्यत्र नकारस्य लोपः अनिदिताम् इत्यनेन यः कृतः, तस्य फलं तु अनुपदमेव अग्रे इतोपि अस्माकं स्पष्टं भविष्यति, अग्रे वयं ज्ञास्यामः। तत्र कथयति सौविशेषणाः नाम तर्हि का स्थितिः एतावता लब्धा? उगितजां सर्वनामस्थाने अधातोः इत्यनेन सूत्रेण नुमः प्रसक्तिम् अत्र कृत्वा, अथवा नुमः अत्र प्रवृत्तिं कृत्वा
तत्र विशेषः नाम तत्र स्थितिः का लब्धा वर्तते, प्राणच् इति स्थितिः लब्धा वर्तते। सुप्रत्ययः परतः वर्तते, तस्यापि हल्ङ्यादिना इत्यनेन लोपः अत्र भवति। अस्तु, कथयति संयोगान्तस्य लोप इति मूले पश्यन्तु। संयोगान्तलोपः नाम प्राणच् इत्यवस्थायां चकारः यः अन्ते वर्तते, सु इत्यस्य तु हल्ङ्यादिना लोपः भवति। चकारः यः वर्तते तस्यापि संयोगान्तस्य लोपः इत्यनेन लोपः भवति। तदेव कथयन् अस्ति। हल्ङ्यादिना सुलोपे सति इति शेषः, नाम हल्ङ्यादिना सुलोपः आदौ अत्र सम्पाद्यः, तदनन्तरं पदस्य अन्ते चकारः अत्र लभ्यते, अतः प्रान् इति स्थितिः तत्र प्राप्ता भवति। सम्यक्। ततः अग्रे कथयति कुत्वेन ङकारः इति। प्रकृते यः नकारः लभ्यते तस्य नकारस्य कुत्वद्वारा ङकारः भवति। सूत्रं पठितं वर्तते अस्माभिः पूर्वं, तद् मूलेऽपि स्मारयन् अस्ति, पश्यन्तु। नुमो नकारस्य कुन् प्रत्ययस्य कुः इति कुत्वेन ङकारः। युनज् जकारस्य लोपे सति तत्र नकारस्य कुत्वे सति युङ् इति रूपं पठितं खलु, युङ् युञ्जौ युञ्जः। तद्वत् अत्रापि नाम अस्य सूत्रस्य प्रवृत्तिः चिन्तनीया, परन्तु तत्र जकारान्तः शब्दः, अयं तु चकारान्तः शब्दः इति स्मर्तव्यम्। सम्यक्। तर्हि कुत्वेन ङकारः लभ्यते, नकारस्य ङकारः लभ्यते अनुनासिकः, अतः प्राङ् इति रूपम् अत्र सिद्धं भवति इति भावः। एवं खलु। तदेव प्राचीनः इति भावः। अन्येपि अर्थाः भवितुमर्हन्ति, तदर्थं कोशः द्रष्टव्यः। सद्यः प्र-उपसर्गपूर्वक अञ्च धातोः गत्यर्थः अस्माभिः स्वीकृतः वर्तते। प्र-उपसर्गयोजनेन च अर्थान्तरप्राप्तिः भवितुम् अर्हति, क्लेशो नास्ति। अस्तु, अग्रे कथयति नाम कुत्वेन ङकारः इति कथयति। कुतः ङकारः एव, नासिकास्थानसाम्यात् इति भावः। नाम कवर्गे विद्यमानः अन्ये भवितुं नार्हन्ति, स्थानसाम्यं नास्ति। नासिका इति स्थानसाम्यम् उभयोः वर्तते, अतः तत्स्थानसाम्यं वा पुरस्कृत्य अत्र नकारस्य नकारः एव भवति। यद्यपि नकारस्य ङकारस्य च पूर्णतया साम्यं नापि स्यात्, नाम अखिलस्थानसाम्यं न स्यात्, समग्रस्थानसाम्यं न स्यात्, यतोहि नकारस्य तालुस्थानत्वमपि वर्तते, स्थानीयत्वमपि वर्तते, ङकारस्य कण्ठस्थानीयत्वमपि वर्तते। अतः तथापि एतादृशस्थलेषु यत्किञ्चित् साम्ये लब्धे तत्र आदेशाः निर्वाह्यन्ते। तदस्माभिः पूर्वमपि असकृतपठितम् अस्ति, तादृशानि स्थलानि दृष्टानि सन्ति। अस्तु, तर्हि प्रथमाविभक्तेः एकवचने प्राङ् इति रूपं सिद्धम्। ततः अग्रे कथयति अनुस्वारपरस्सवर्णं प्राञ्चौ। नाम प्रथमाविभक्तेः द्विवचनस्य रूपम् अत्र साधयितुम् आरभते। किं कथयति नाम प्राच औ इत्यत्र प्राच इति एतावती स्थितिः कथं लब्धा इति तु पूर्वदेव तत्र स्मर्तव्यं। नाम तदेव प्र अनच् तत्र अनिदां हलोतः याः क्ङिति इत्यनेन सूत्रेण नकारस्य लोपः इति स्थितिर्नुमि, नाम सर्वनामस्थाने अधातोः इत्यनेन नुं भवति, प्राण च औ इति भवति, नश्चावदान्तस्य झलिति नकारस्य अनुस्वारः। सम्यक्।
नाम मूले यदुक्तं किम् अनुस्वारपरसवर्णं, तर्हि अनुस्वारः केन? नश्चापदान्तस्य झलि इत्यनेन का स्थितिः लब्धा? प्राङ् च औ अग्रे कथयति अनुस्वारस्य यै परसवर्णः इति तस्य परसवर्णो ञकारः, नाम यै परतः तस्य नकारस्य ञकारः लभ्यते। अतः प्राञ्च इति तत्र सिद्धं भवति। नाम प्राञ्च इति स्थितिः सिद्धा इति लभ्यते, ततः औ परतः अस्ति एव। अतः प्राञ्च औ प्राञ्चौ इति रूपं सिद्धं भवति। कथयति नस्यश्चुत्वं तु न भवति, नाम प्रा न च स्तोश्चुनाश्चुः श्चुत्वं यदि स्यात् तर्हि अपि नकारस्य ञकारः एव खलु लप्स्यते। अतः किमर्थमादौ अनुस्वारसम्पादनं ततः परसवर्णत्वं श्चुत्वमेव विधीयताम्। न शारङ्गिञ्जयः इत्यादिषु यथा कृतं खलु तद्वत् तदुच्यमानं वर्तते। नाम नस्य नाम प्राण च इत्यत्र यः नकारः वर्तते तस्य श्चुत्वं तु न भवति। कुतः? अनुस्वारं प्रति तस्य असिद्धत्वात् इत्यर्थः। नाम तत्र अनुस्वारः यः वर्तते तं प्रति श्चुत्वस्य असिद्धत्वं भवति। नाम असिद्धत्वात् श्चुत्वस्य प्रवृत्तिः न भवति, अनुस्वारः एव आदौ प्रवर्तते। यतोहि त्रिपाद्याम् अनुस्वारविधानं पूर्वं, श्चुत्वविधानं परतः। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वम्। अतः उभयोः प्राप्तौ सत्याम् असिद्धं यत् तन्न प्रवर्तते, सिद्धं यत् तदेव प्रवर्तते इति भावः। एवं खलु का स्थितिः, किं स्थानम् अनयोः उभयोः तत्र वर्तते इति चेत् अनुस्वारस्य यै परसवर्णः अष्टमाध्यायस्य चतुर्थपादस्य 58 सूत्रं भवति। एवं खलु तर्हि स्तोश्चुनाश्चुः इति तु 40 सूत्रं भवति। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं भवति इत्युच्यते किल। तर्हि नाम अष्टमाध्यायस्य चतुर्थपादस्य 40 सूत्रं स्तोश्चुनाश्चुः किं तद् अनुस्वारविधानं केन कृतं? नश्चापदान्तस्य झलि इत्यनेन खलु। सत्यं सत्यं सत्यम्। अनुस्वारं प्रति तस्य असिद्धत्वात् श्चुत्वस्य असिद्धत्वात् इति खलु। तर्हि अस्माभिः अनुस्वारविधायकं शास्त्रं यद्वर्तते नश्चापदान्तस्य झलि, एवं खलु। अपि च स्तोश्चुनाश्चुः इति च यद्वर्तते तयोः मध्ये अयं निर्णयः कर्तव्यः इति चेत् नश्चापदान्तस्य झलि पुनः श्रूयताम् अष्टमाध्यायस्य तृतीयपादस्य 24तमं सूत्रं। सम्यक्। ततः श्चुत्वं स्तोश्चुनाश्चुः इति तु अष्टमाध्यायस्य चतुर्थपादस्य 40 सूत्रं भवति। एवं सत्यम्। अधुना विषयः स्पष्टः। अतः श्चुत्वम् असिद्धं भवति, अतः आदौ अत्र अनुस्वार एव प्रवर्तते इति। नाम अनुस्वारश्चुत्वयोः कर्तव्ययोः प्रकृते आदौ नाम असिद्धत्वात् श्चुत्वं निवृत्तं भवति। प्रकृते अनुस्वारः एव यः सिद्धः वर्तते सः एव अनुस्वारविधानमेव अत्र प्रवर्तते इति भावः। अस्तु, तर्हि किं रूपं सिद्धं? प्राञ्चौ इति आयातं बहुवचने।
जस् इति भवति तस्य अस् इति अवशिष्यते। पूर्वदेव सर्वापि प्रक्रिया अस्ति। प्राच् अस् इत्यवस्थायां नुम् भवति। प्रानच् अस् तदेव अनुस्वारः भवति, परसवर्णश्च भवति। प्राञ्चः, प्राङ् प्राञ्चौ प्राञ्चः इति रूपं तत्र सिद्धं भवति। सम्यक्। द्वितीया विभक्तेः एकवचनस्यापि रूपं मूले प्रदत्तं वर्तते। प्राञ्चं पूर्वदेव प्रक्रिया वर्तते। अम् इति प्रत्ययः विशिष्यते तावदेव। द्विवचने प्राञ्चौ इति च रूपं भवति। समीचीनम्। इति सुटि परतः रूपाणि सिद्धानि। प्राङ् प्राञ्चौ प्राञ्चः, प्राञ्चं प्राञ्चौ। बहुवचने प्राञ्चः इति न भवति। द्वितीया बहुवचने प्राञ्चः इति न भवति। तत्र तु प्राचः इति रूपं साधनीयं वर्तते। परन्तु ततः पूर्वं केचन विशेषाः अथवा कानिचन सूत्राणि अथवा कौच तत्र सूत्रं विधानानि, कानिचन विधानानि अत्र पठनीयानि सन्ति। अस्तु, तत्र कथयति अग्रे। शसादावचि नुम अभावात्, नाम नुम् तु न प्रवर्तते। केन उदिचां सर्वनामस्थाने अधातोः। तदर्थं सर्वनामस्थानसंज्ञकः एव परतः अपेक्षितः, अतः नुम् तु न भवति। कथयति शसादावचि नुमभावात् प्र अच् अस् इति स्थिते। एवं खलु प्राच् अस् इति च तत्र नाम सवर्णदीर्घः भवति। प्राच् अस्। यद्यपि प्राचस् इति मेलयामः तत्र सस्यऋत्विसर्गे सति प्राचः इति रूपं सिद्धं भवति। परन्तु अत्र सन्ति केचन विशेषाः, ते श्रोतव्याः, पठनीयाश्च। कथयति प्र अच् अस् इति स्थिते सूत्रमारभ्यते। अचः इत्यस्ति सूत्रम्। अङ्गाधिकारस्थमेव इदं सूत्रं भवति। षष्ठं सूत्रं षष्ठीविभक्तेः एकवचनम् अस्मिन् एकसूत्रात्मके पदे भवति। षष्ठ्यन्तं षष्ठ्येकवचनान्तमिदं भवति। सम्यक्। कथयति अचः इति अञ्चुधातोः अनिदिताम् इति लुप्तनकारस्य षष्ठ्यन्तम्। नाम अचः इत्यत्र षष्ठ्यन्तम् इत्युक्तं, परन्तु तत्र मूलशब्दः कः? अच्। सः कः? तस्य परिचयः कार्यमाणः वर्तते। किं सः अच् इति प्रत्याहारो वा, यस्मिन् सर्वेपि स्वराः तत्र अन्तर्भवन्ति इत्येतत् मैवम्। अत्र व्याख्यानबलात् अथवा लक्ष्यानुरोधेन नाम अञ्चु यः धातुः तस्य अनिदितां हलोपधायाः क्ङित् इत्यनेन सूत्रेण तत्र यः अच् इति अवशिष्यते धातोः स्वरूपं तद् अत्र स्वीक्रियते। कथयति इति लुप्तनकारस्य षष्ठ्यन्तम्। कथयति भस्य इत्यधिकृतम् आभीयम् अस्ति इदम्। आभीयम् इति वक्तुं शक्यते वा? सत्यम्, आभीयमपि अस्ति, आभीयम् अस्ति इति। अभिना नाम सिद्धवदत्रावहात् इत्येतस्य क्षेत्रे अपि इदमन्तर्भवति। अस्तु, परन्तु तस्य प्रयोजनम् अत्र तु सद्यः न स्मरामः। अपेक्षानुसारम् अग्रे स्मरिष्यते। सिद्धवदत्रावहात् इति तिङन्तेषु च पठिष्यते बहु नाम। सद्यः तस्य प्रसङ्गः नास्ति। एवमेव स्मृतमतः किञ्चित् उक्तं भवतु। आं, तर्हि किं कथयति भस्य इत्यधिकृतम्। एवं खलु अल्लोपो नः इत्यतः अल्लोप इत्यनुवर्तते। तदाह लुप्ते इति नाम सूत्रार्थं पश्यामः। लुप्तनकारस्य अञ्चतेः
लुप्तनकारस्य इति सूत्रादेव अर्थः आगतः, यतोहि लुप्तनकारस्य एव अञ्च इत्यत्र अञ्च इत्यस्य नाम अच्, अञ्च इत्यत्र नकारलोपानन्तरम् अच् इति यः अवशिष्यते तस्य अत्र पाठः इति भावः। सम्यक्। कथयति लुप्त नकारस्य अञ्चतेः, नाम अञ्च इति धातुः यः लुप्तनकारः वर्तते, भस्य नाम भसंज्ञां यदा सः प्राप्नोति तावान् भागः नाम अच् इति भागः, अकारस्य लोपः स्यात्, नाम अकारस्य लोपः भवति। एवं खलु या स्थितिः अस्माकं पुरतः वर्तते, का प्र अच् अस्, तस्यां स्थितौ अयम् अच् लुप्तनकारोऽपि वर्तते, भसंज्ञकोऽपि अस्ति। सम्यक्। अतः अस्य यः अकारः तस्य लोपः भवति इति। सम्यक्। तर्हि कथयति नाम प्र अच् अस् इत्यवस्थायाम् अस्य सूत्रस्य प्रवृत्तेः अनन्तरं का स्थितिः लभ्यते, तां स्थितिं कथयति। किम् इत्यकारलोपे प्र च अस् इति स्थिते। एवं खलु नाम अकारस्य अच् इत्यस्य अकारः लुप्तः, प्र च अस् इति स्थिते, नाम एषा स्थितिः अधुना लब्धा। लक्ष्यं किमस्ति, प्राचः इति साधनीयम्, अकारस्तु गतः। तर्हि किं कर्तव्यं, तर्हि प्र इति उपसर्गः यः वर्तते तत्र यः अकारः वर्तते तस्य दीर्घः यदि उच्येत तर्हि प्राचः इति रूपं सिद्धं भवति। तदर्थमग्रे सूत्रमुच्यमानं वर्तते पुनः एकं, किं चौ इति। सम्यक्। चौ इत्यत्र तत्र एकमेव पदं भवति, सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। एवं खलु कथयति नाम चौ नाम किम् अत्र कथयति, अञ्चुधातोः उकारान्तस्य, नाम अञ्चुधातुः यः उकारान्तः वर्तते तस्य लुप्तनकाराकारस्य, नाम यदा यस्याम् अवस्थायां तस्य नकारोऽपि लुप्तः भवति अकारोऽपि लुप्तः भवति। पश्यन्तु, प्र च अस् इत्यवस्थायाम् अयं चकारः यः वर्तते, च यः श्रूयमाणः वर्तते सः वस्तुतः कः आसीत्, अञ्चु इति आसीत्। तस्य न उकारस्तु तत्र इतिशून्यकः भवति इति उच्यते एव, परन्तु नकारस्यापि लोपः भवति जातः वर्तते, अकारस्यापि लोपः जातः वर्तते। कथयति नकारस्य चौ इति सप्तम्यन्तं, नाम तत्र अनुबन्धसहितस्य निर्देशः कृतः वर्तते, उकारः स्वीकृतः वर्तते। यद्यपि प्रयोगवेलायां तु तस्यापि ग्रहणं न भवति, परन्तु तत्र निर्देशार्थं तस्य ग्रहणं कृतं वर्तते। कथयति चौ इति सप्तम्यन्तम्। सम्यक्। नाम चौ इत्यनेन अच् इति अञ्चु इति धातुः एव गृह्यते, परन्तु कीदृशः, यस्य अकारस्यापि लोपः जातः वर्तते, नकारस्यापि लोपः जातः वर्तते, अवशिष्टः कः अस्ति, चु इति अस्ति। यद्यपि अत्र तु उकारोऽपि नास्ति, परन्तु निर्देशार्थम् अनुबन्धः स्वीकृतः स्पष्टतार्थञ्च, अन्यथा चि इत्यपि वक्तुं शक्नोति स्म। अत्र मुनिः स्वतन्त्रः, अथवा प्रयोजनान्तरं कदाचित् स्यात् द्रष्टव्यम्। प्रयोजनं सद्यः तु एतावदेव ज्ञायते यत् अत्र प्रकृते अयं धातुः स्वीकृतः वर्तते, चौ इति सप्तम्यन्तं। तर्हि अत्र विद्यमानेन चु इति शब्देन कः ग्राह्यः, नाम अञ्चधातुः एव ग्राह्यः, तादृशः ग्राह्यः यस्य अकारस्य नकारस्य च उभयोः लोपः जातः वर्तते, स च प्रकृते दृश्यमानः एव अस्ति। सम्यक्। एतावदुक्तवान्, इतः अग्रे वयम् अग्रिमे पाठे द्रक्ष्यामः, नाम अत्र किं किम् अनुवर्तते इति सर्वं, कश्च सूत्रार्थः भवति, किमर्थं च इदं सर्वं प्रपञ्चनम् आरब्धं वर्तते, साक्षादेव कुतः प्राचः इति रूपं न साधितं, तत्सर्वम् अग्रिमे पाठे वयं पठिष्यामः।
मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अयम् 58 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।